हिरण्यवर्णां हरिं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपुरवाङ्रथमज्ञां हस्तिनादा प्रमोदने श्रियं देवी मुपावहे श्रीरां देवी अजुषताम् कांसोस्मितां हिरण्यप्राकारां वादां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवहे श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीरमे नश्यतां त्वां गृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदकबिल्वः तस्य फलानि तपसानुदन्तु यान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासाबलां ज्येष्ठां लक्ष्मीनाशयाम्यहम् अभूतिव समृद्धिं च सर्वां निरनुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यणीम् ईश्वरीं सर्वभूतानां कामिहोपावहे श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमण्डस्य महि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भवतो श्रियं वासय मे कुले मातरं पद्ममालिनी आपः सृजन्तु स्निग्धानि श्रियगलितवश मे गृहे नीच देवीं मातरं श्रियं वासय मे कुले आर्द्रां कुशकर्णीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तम आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषानहम् यः शुचि प्रयतो भूत्वा जुह्यादाज्यमनवहम् सूक्तं पञ्चदशश्चं च श्रीकामः सततं जपेत् पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मधरायताक्षे विश्वप्रिये विष्णुमनोनुकूले तत्त्वत्पादपद्मं मयि सन्निधत्स्व पद्मानने पद्मौरु पद्माक्षि पद्मसम्भवे तन्मे भजसे पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि गोदायि वरदायि महागणे धर्मे जोषां देवी सर्वकामं च देहि मे पौत्रपौत्रधनं धान्यं हस्तश्वाश्वतरीरथं प्रजानां भवसि माता आयुष्मन्तः करोतु मे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसो धनमिन्द्रो बृहस्पतिर्वर्णो धनमश्विना वैरतेन सोमं पिबतो वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः नामोऽर्जुनो च वात्सायं नादो भुवना शुभावती भवन्ति कृतमूल्यानां भक्त्या श्रीसूक्तजापिनां सरसीजनिलये सरोवरहस्ते धवलदलांशुकण्ठमालिशोभे भगवती हरिवल्लभे मनोगे त्रिभुवन भूरि हरि प्रसीद मह्यम्
विष्णुपत्नी क्षमां देवी माधवी माधव प्रिया लक्ष्मी प्रिय सखी भूमि नमांचलयुर्वल्लभा महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दः कर्दमः श्रीदश्चिरलीतरीसुषा ऋषयस्य पुत्राश्च श्रीदेवीर्देवतामता शोकमनस्तापा नश्यन्तु मम सर्वदा श्रीरवचस्वमायुष्यमारोग्यमाभिधाक्षोभमानन्महीयते धान्यं पशुं गौपुत्रलाभं सततं वत्सरं दीर्घमायुः